नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् गजेन्द्रमोक्षमिति षड्विंशतितम दशकात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। कुम्भोद्भूति संभृतकोपभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाधेनं प्रत्यगात् सोऽभिलेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। अतः श्लोकस्य पदच्छेदः कुम्भोद्भुतिः संवृतकोपभारः स्तब्धात्मा त्वं हस्तिभूयं भज इति शप्त्वा अध येनं प्रत्यगात् सः अपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। अनन्तरम् अन्वयः संवृतकोपभारः स्तब्धात्मा कुम्भोद्भूतिः त्वं हस्तिभूयं भज इति येनं शप्त्वा प्रत्यगात् अथ सः अपि त्वत्स्मृतिव्यक्तिधन्यं हस्तीन्द्रत्वं लेभे। अन्ते सारांशश्च आदित्यार्थम् इन्द्रद्युम्नसमीपमागतः कुम्भोद्भवः अगस्त्यमुनिः राजा तम् अनादृतः इति मन्वनः कोपाक्रान्तः सन् केवलम् अहङ्कारी त्वं हस्तिरूपेण भवति इति तं शशाप। राजा इन्द्रद्युम्नश्च भवद्भक्त्या धन्यां गजवीरावस्थां प्राप च। एषः एव श्लोकस्य आशयः। धन्यवादः।